श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ सप्तविंशोऽध्यायः நான்காவது ஸ்கந்தம் 27வது அத்தியாயம். புரஞ்சனனின் நகரை சண்டவேகன் தாக்குதல். காலகணிகையின் வரலாறு. நாரத உவாச்ச இத்தம் புரஞ்சனம் சத்ர்யக் வசமானீய விப்ரமைः पुरञ्जनी महाराज रेमे रमयति पतिं स राजा महिषीं राजन् सुस्नातां रुचिराननां कृतस्वस्त्ययनां तृप्ताम् अभ्यनन्दतु भागताम् तयोपगूढः परिरब्धकन्दरो रहोनुमन्त्रैरपकृष्टचेतनः न कालरंहो बुबुधे दुरत्ययं दिवानिशेति प्रमदा परिग्रहः शयान उन्नद्धमदो महामना महार्हतल्पे महिषी भुजोपदीः तामेव वीरो मनुते परं यतस्तमोभिभूतो न निजं परञ्च यत् तयैवं रममाणस्य कामकश्मलचेतसः क्षणार्धम् इव राजेन्द्र व्यतिक्रान्तं नवं वयः तस्याम् अजनयत् पुत्रां पुरञ्जन्यां पुरञ्जनः शतान्येकादश विराट् आयुषोर्धमताद्यगात् दुहित्रोर्दशोत्तरशतं पितृमातृयशस्करीः शीलौदार्यगुणोपेताः पौरञ्जन्यः प्रजापते स पञ्चालपतिः पुत्रान् पितृवंशविवर्धनान् दारैः संयोजयामास दुहितृशत्रुशैर्वरैः पुत्राणां चाभवन् पुत्रा एकैकस्य शतं यैर्वै पौरञ्जनो वंशः पञ्चालेषु समेधितः तेषु तद्रिक्तहारेषु गृहकोशानुजीविषु निरूढेन ममत्वेन विषयेष्वन्वपद्यत ईजे च क्रतुभिर्घोरैर्दीक्षितः पशुमारकैः देवान् पितॄन् भूतपतीन् नानाकामो यथा भवान् युक्तेष्वेवं प्रमत्तस्य कुटुम्बासक्तचेतसः आससादस वै कालो यो प्रियः प्रिययोषितां चण्डवेग इति ख्यातो गन्धर्वाधिपतिर्नृप गन्धर्वास्तस्य बलिनः षष्ट्युत्तरशतत्रयम् गन्धर्व्यस्तादृशीरस्य मैथुन्यश्च सितासिताः परिवृत्या विलुम्पन्ति सर्वकामविनिर्मितां ते चण्डवेगानुचराः पुरञ्जनपुरं यदा हर्तुमारेभिरे तत्र प्रत्यशेदत्प्रजागरः स सप्तभिशतैरेकाविंशत्या च शतं समाः पुरञ्जनपुराध्यक्षो गन्धर्वैर्युयुधे बली क्षीयमाने स्वसम्बन्धे कस्मिन् बहुभिर्युधा चिन्तां परां जगामार्तः स राष्ट्रपुरबान्धवः स एव पुर्यां मधुबुक् पञ्चालेषु स्वपार्षदैः उपनीतं बलिं गृह्णन् स्त्रीजितो नाविदद्भयं कालस्य दुहिता काचित् त्रिलोकीं वरमिच्छति पर्यटन्ती न बर्हिष्मन् प्रत्यनन्दत कश्चन दौर्भाग्येनात्मनो लोके विश्रुता दुर्भगेति सा या तुष्टा राजर्षयेतु वृताधात् पूरवे वरं कदाचित् अटमाना सा ब्रह्मलोकान् महीं गतं वव्रे बृहद्व्रतं मां तु जानति काममोहिता मयि संरभ्य विमुलम् अदाच्छापं सुदुस्सहं
स्थातुम् अर्हसि नैकत्र मत्याज्ञाविमुखो मुने ततो विहतसङ्कल्पा कन्यकायवनेश्वरं मयोपदिष्टमासाद्य वव्रे नाम्ना भयं पतिम् वृषभं यवनानां त्वां वृणे वीरेप्सितं पतिं सङ्कल्पस्त्वयि भूतानां कृतः किल नरिष्यति द्वाविमौ अनुशोचन्ति बाला वसदवग्रहौ यल्लोकशास्त्रोपनतं नराति न तदिच्छति अथो भजस्व मां भद्र भजन्ति मे दयां कुरु एतावान् पौरुषो धर्मो यदातान् अनुकम्पते कालकन्योदितवचो निशम्य यवनेश्वरः चिकीर्षुर्देवगुह्यं सस्मितं ताम् अभाषत मया निरूपितस्तुभ्यं पतित्रात्मसमाधिना नाभिनन्दति लोकोऽयं त्वाम् अभद्रामसम्मताम् त्वम् अव्यक्तगतिर्पुंष्व लोकं कर्म विनिर्मितं याहि मे पृतनायुक्ता प्रजानाशं प्रणेष्यसि प्रज्वारोऽयं मम भ्राता त्वं च मे भगिनी भव चरां युवाभ्यां लोकेऽस्मिन् अव्यक्तो भीमसैनिकः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने 27ोऽध्यायः गोपिका जीवनस्मरणं गोविन्द गोविन्द हरे नमः हरे नमः हरे नमः।